श्रीगणेशाय नमः नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं पालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननम् प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्भोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं पालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नपयं तस्य सर्वसिद्धिकरं प्रभो द्वादसैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्याद्धि लभते विद्यां धनाद्धि लभते धनं पुत्राद्धि लभते पुत्रान् मोक्षाद्धि लभते गतिम् विद्याद्धि लभते विद्यां धनाद्धि लभते धनम् पुत्राद्धि लभते पुत्रान् मोक्षाद्धि लभते गतिम् जपेद्गणपतिस्तोत्रम् षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यस्य लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः अष्टभ्यो ब्राह्मणेभ्यस्य लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः गणेशस्य प्रसादतः गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशन गणेशस्तोत्रं सम्पूर्णम्